दशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रे जगत्पालनकारिणीं। जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां। हरिं प्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धविद्याधरगणैर्युतां। मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम्। आद्यामाद्यगुरुराद्या माद्यानाथप्रपूजितां। श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरासुन्दरी बाला मबलागणभूषितां। शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्वशिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां। सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रे शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजां अष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम्। अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं। कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रां च बगलामुखीं। सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रे जगत्पालनकारिणीं। जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां। हरिं प्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध
विद्याधरगणैर्युतां मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्या माद्यानाथ प्रपूजितां श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरी महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्री शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिं प्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरगणैर्युतां मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्या माद्यानाथ प्रपूजितां श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां
त्रिपुरासुन्दरी बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्री शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिं प्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्री शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं
लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरिवल्लभे प्रणमामि जगद्धात्रे जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिं प्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरगणैर्युतां मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वशिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयां अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरी महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रे शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरिवल्लभे
प्रणमामि जगद्धात्री जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिं प्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरगणैर्युतां मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरुराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्या महेश्वरी महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्री शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिं प्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरगणैर्युतां मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां
नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्री शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिं प्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरगणैर्युतां मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां
ब्रह्मविष्णुहरप्रियां सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्री शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे प्रणमामि जगद्धात्री जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिं प्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धविद्याधरगणैर्युतां मन्त्रसिद्धिं प्रदां योनिं सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरुराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्ना पूर्णापद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरासुन्दरी बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिं प्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयाम् अर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्री शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं
कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिं प्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये।